प्रद्युम्नो रौक्मिणेय सकलु तव कलाशम्बरेण हृदस्थं हत्वा रत्या सहाप्तो निजपुरमहरद्रुक्मिकन्यां च धन्यां तत्पुत्रोदानिरुद्धो गुणनिधिरवहद्रोदनां रुक्मिपौत्रीं तत्रोद्वाहे गदस्त्वं न्यवधि मुसलिना रुक्म्यभि द्यूतवैरात्। प्रद्युम्नः रौक्मिणेयः सः खलु तव कला शम्परेण आहृतः तं। प्रद्युम्नो रौक्मिणेय सकलु तव कला शम्बरेणाहृतस्थं हत्वा रत्या सह आप्तः सहाप्तो निजपुरम् अहरद् निजपुरमहरद् रुक्मिकन्यां च धन्यां हत्वा रत्या सहाप्तो निजपुरमहरद् रुक्मिकन्यां च धन्यां तत्पुत्रः अद अनिरुद्धः तत्पुत्रोदानिरुद्धो गुणनिधिः अवहद् गुणनिधिरवहद् रोजनां रुक्मिपौत्रीं रोजना रुक्मिपौत्रीं तत्पुत्रोदानिरुद्धो गुणनिधिरवहद् रोजनां रुक्मिपौत्रीं तत्र उद्वाहे तत्रोद्वाहे गदः त्वं गदस्त्वं न्यवधि मुसलिना रुक्मि अभि रुक्म्यभि द्यूतवैराद् तत्रोद्वाहे गदस्त्वं न्यवधि मुसलिना रुक्म्यभि द्यूतवैराद्। बाणस्य सा बलिसुदस्य सहस्रबाहोर्माकेश्वरस्य महिदा दुहिता किलोषा त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहादुराभूत्। बाण अस्य बाणस्य सा बलिसुदस्य सहस्रबाहोः माहेश्वर अस्य महिदा दुहिता किल उषा। बाणस्य सा बलिसुदस्य सहस्रबाहोर्माहेश्वरस्य महिदा दुहिता किलोषा। त्वद् पौत्रम् एनम् अनिरुद्धम् अदृष्टपूर्वं स्वप्ने अनुभूय भगवन् विरहाद् विरहादुरा अभूद् विरह आदुरा अभूद्। त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहादुराभूद्। योगिन्यदीव कुशला खलु चित्रलेखा तस्या सखी विलिगदी तरुणानशेषान् तत्रानिरुद्धमुषया विदितं निशायामानेष्टयोगबलदो भवदो निकेताद्। योगिनी अतीव कुशला खलु चित्रलेखा तस्याः सखी विलिगदी तरुणान् अशेषान्। योगिन्यदीव कुशला खलु चित्रलेखा तस्या सखी विलिगति तरुणानशेषान्। तत्र अनिरुद्धम् उषया विदितं निशायाम् आनेष्ट योगबलदः भवदः निकेताद्। तत्रानिरुद्धमुषया विदितं निशायामानेष्ट योगबलदो भवदो निकेताद्। कन्यापुरे दयिदया सुगमारमन्दं चैनं कदञ्चन बबन्धुषि शर्वबन्धौ। श्रीनारदोक्त तदुदन्तदुरन्तरोषैस्त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्दा। कन्यापुरे दयिदया सुगम् आरमन्दं च एनं कदञ्चन बबन्धुषि शर्वबन्धौ। कन्यापुरे दयिदया सुगमारमन्दं चैनं कदञ्चन बबन्धुषि शर्वबन्धौ। श्रीनारद उक्त तद् उदन्त दुरन्त रोषैः त्वं तस्य शोणितपुरं यदुभिः न्यरुन्दाः। श्रीनारदोक्त तदुदन्त दुरन्तरोषैस्त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्दा। पुरीपालशैलप्रियदुहितृनादोऽस्य भगवान् समं भूतव्राधैर्यदुबलमशङ्गं निरुरुदे। महाप्राणो बाणो स्लडिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहन्द्रा जगडिषे। पुरीपालशैलप्रियदुहितृनादः अस्य भगवान् समं भूतव्रातैः यदुबलम् अशङ्कं निरुरुदे। पुरीपालशैलप्रियदुहितृनादोऽस्य भगवान् समं भूतव्रातैः यदुबलम् अशङ्कं निरुरुदे। समं भूतव्रातैर्यदुबलमशङ्कं निरुरुदे। महाप्राणो बाणो स्लडिति युयुधानेन युयुधे। महाप्राणः बाणः स्लडिति युयुधानेन युयुधे। गुहः प्रद्युम्नेन त्वम् अपि पुरहन्त्रा जगडिषे। गुहप्रद्युम्नेन त्वमपि पुरहन्त्रा जगडिषे। निरुद्धासे शास्त्रे मुमुहुषि तवास्त्रेण गिरिशे धृता भूता भीता प्रमदकुलवीरा प्रमदिदा। परास्कन्द स्कन्द कुसुमशरबाणैश्च सजीवा सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिबिदे। निरुद्ध अशेष अस्त्रे मुमुहुषि तव अस्त्रेण गिरिशे द्रुदा भूदाः बीदाः प्रमद कुलवीराः प्रमदिदाः। निरुद्धाशेषास्त्रे मुमुहुषि तवास्त्रेण गिरिशे द्रुदा भूदा बीदा प्रमदकुलवीरा प्रमदिदा। परास्कन्धद स्कन्तः कुसुमशरबाणैः च सजीवः सः कुम्भाण्डः भाण्डं नवम् इव बलेन आशु बिबिदे। परास्कन्दस्कन्द कुसुमशरबाणैश्च सजीव स कुम्भाण्डो भाण्डं नवमिव बलेनाशु बिबिदे। चापानां पञ्चशत्या प्रसभमुपगदे छिन्नचापेदबाणे व्यर्थे यादे समेदो ज्वरपदिरशनैरज्वरितोज्वरेण ज्ञानी स्तुत्वा ददत्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तर्ज्ञानवन्दो बीजबहुतमसा रौद्रज्येष्ठा हि रौद्रा। चापानां पञ्चशत्या प्रसभम् उपगदे छिन्नचापे अद बाणे। चापानां पञ्चशत्या प्रसभमुपगदे छिन्नचापेदबाणे व्यर्थे यादे समेतः ज्वरपदिः अशनैः अज्वरि त्वद् ज्वरेण व्यर्थे यादे समेदो ज्वरपदिरशनैरज्वरि त्वज्वरेण। ज्ञानी स्तुत्वा अद दत्त्वा तव चरितजुषां विज्वरं सः ज्वरः अगाद। ज्ञानी स्तुत्वा दत्त्वा तव चरितजुषां विज्वरं सज्वरोगाद। बाणं नानायुधोग्रं पुनरभिपदिदं दर्पदोषाद्विदन्वन् निर्लोनाशेषदोषं सपदि बुबुदुषा शङ्करेणोपगीता। तद्वाजाशिष्टबाहुद्विदयमुभयदो निर्भयं त्वत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगम सानिरुद्धः सहोष। बाणं नाना आयुध उग्रं पुनः अभिपदिदं दर्पदोषाद् विदन्वन्। बाणं नानायुधोग्रं पुनरभिपदिदं दर्पदोषाद् विदन्वन् निर्लून अशेषदोषं सपदि बुबुदुषा शङ्करेण उपगीतः। निर्लूनाशेषदोषं सपदि बुबुदुषा शङ्करेणोपगीता। तद् वाजा शिष्टबाहु द्विदयम् उभयतः निर्भयं त्वत्प्रियं तं तद्वाजाशिष्टबाहु द्विदयमुभयतो निर्भयं त्वत्प्रियं तं मुक्त्वा तद् दत्तमानः निजपुरम् अगमः स अनिरुद्धः स उषः। मुक्त्वा तद्दत्तमानो निजपुरमगम सानिरुद्धः सहोषा। मुहुस्तावश्चक्र वरुणमजयो नन्दहरणे यमं बालानीदौ दवदहनपाने निलसगं विधिं वल्सस्ते गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षे तदयमवतारो जयति ते। मुहुः तावद् शक्रं मुहुस्तावश्चक्रं वरुणम् अजयः नन्दहरेण यमं बालानीधौ दवदहनपाने अनिलसगं मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं बालानीदौ दवदहनपाने अनिलसगं विधिं वल्सस्तेये गिरिशम् इह बाणस्य समरे विभो विश्व उत्कर्षि तद् अयम् अवतारः जयदिते विधिं वल्सस्तेये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षि तदयमवतारो जयदिते। द्विजरुषाकृकलासवबोर्धरा मृगनृपं त्रिदिवालयमाभयन् निजजने द्विजभक्तिमनुत्तमामुपदिशन् पवनेश्वर पाहि माम्। द्विजरुषा कृगलासवबुः धरं मृगनृपं त्रिदिव आलयम् आपयन्। द्विजरुषा कृगलासवबुर्धरं मृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिम् अनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। पवन ईश्वर पाहि माम्। निजजने द्विजभक्तिमनुत्तमामुपदिशन् पवनेश्वर पाहि माम्।